शान्तिः पवमानः सुवर्जनः पवित्रेण विचर्षणिः पुनन्तु मा देव जनाः पुनन्तु मनवोधिया आयवः पुनाहिमा येन देवा पुनता येनापो दिव्यङ्गशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ विना वेङ्कटेशं ननाथो ननाथः सदा अखिलांड कोटि ब्रह्मांड नायका आनंद निलय वर परिपा